ॐ श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हरदिवं तोष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्तभागस्य दिवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। चतुर्थे अस्मिन् पाठे तत्र सर्वादौ तावत् दीपी दीप्तौ इति धातुः पठितः। ततः क्रमशः पूरी आप्यायने तूरी गतित्वर्णहिंसनयोः धूरी गूरी हिंसागत्योः धूरी जूरी हिंसावयोहान्योः शूरी हिंसास्तम्भनयोः चूरीदाहे तप ऐश्वर्ये वा ऋतुवर्णे क्लिश उपतापे काश्रुदीप्तौ वाश्रुशप्ते इति एते धातवः अस्माभिः गते पाठे पठिताः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। पक्षान्तरे इति वावृतु इति पाठपक्षे इत्यर्थः। वावृत्यते इति वृणोति इत्यर्थः। अपेक्षते इति यावत् वावृतुधातोः प्रयोगं दर्शयति। ततो वावृत्यमानेति अपेक्षमाणेत्यर्थः। न्यविक्षत इति नेर्विषः इति आत्मनेपदम् शल इगुपधादनिटः क्षः इति क्षः इति एतावत्पर्यन्तः च भागः व्याख्यायाः स्पृष्टः। अधुना वयम् अग्रिमं पाठम् आरभामहे। चतुर्थः पाठः सम्पन्नः। अधुना तावत् पञ्चमः पाठः दिवादिप्रकरणस्य अस्माकं क्रमे आरब्धो भवति। तत्र ग्रन्थकारः अग्रे कथयन्नस्ति। अथ पञ्चस्वरितेतः व्याख्याता अपि तत्र कथयन्नस्ति। अथ पञ्चस्वरितेत इति शप आक्रोशे इत्यन्ताः इत्यर्थः। अग्रे धातुः पठिष्यते आक्रोशार्थे शप इति तावत् पर्यन्ताः। अधुना पञ्चधातवः स्वरितेतः पठनीयाः। स्वरितेत्वस्य फलं वयं जानीमः। एतत् स्वरितञ्यतः कर्तरि आत्मनेपदम् क्षन्तव्यः। स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इति। ततः तत्र प्रथमः धातुः दृश्यते मृष इति। मृष तितिक्षायाम् इति। तत्र तितिक्षा अर्थात् क्षमा अथवा सहनम्। अतः उभयपक्षीयाणि रूपाणि अत्र अस्माभिः वक्तव्यानि। मृष्यति मृष्यतः मृष्यन्ति मृष्यसि मृष्यथः मृष्यथः मृष्यामि मृष्यावः मृष्यामः मृष्यते मृष्येते मृष्यन्ते मृष्यसे मृष्येथे मृष्यध्वे मृष्ये मृष्यावहे मृष्यामहे इति लट्। लिटि ममर्ष ममृषतुः ममृषुः ममर्षिथ ममृषथुः ममृष ममर्ष ममर्षिव ममर्षिम। आत्मनेपदपक्षे ममृषे ममृषाते ममृषिरे ममृषिषे
ममृषाथे ममृषिध्वे ममृषे ममृषिवहे ममृषिमहे। लुटि मर्षिता मर्षितारो मर्षितारः मर्षितासि मर्षितास्थः मर्षितास्था मर्षितास्मि मर्षितास्वः मर्षितास्मः। लुटि मर्षिता मर्षितारो मर्षितारः मर्षितासे मर्षितासाथे मर्षिताध्वे मर्षिताहे मर्षितास्वहे मर्षितास्महे। लृटि मर्षिष्यति मर्षिष्यतः मर्षिष्यन्ति मर्षिष्यसि मर्षिष्यथः मर्षिष्यथः मर्षिष्यामि मर्षिष्यावः मर्षिष्यामः। आत्मनेपदे मर्षिष्यते मर्षिष्येते मर्षिष्यन्ते मर्षिष्यसे मर्षिष्येथे मर्षिष्यध्वे मर्षिष्ये मर्षिष्यावहे मर्षिष्यामहे। ततः लोटि मृष्यतु मृष्यतात् मृष्यतां मृष्यन्तु मृष्य मृष्यतात् मृष्यतुं मृष्यता मृष्याणि मृष्याव मृष्यामः। आत्मनेपदपक्षे तत्र मृष्यतां मृष्येतां मृष्यन्तां मृष्यस्व मृष्येतां मृष्यध्वं मृष्यै मृष्यावहै मृष्यामहे। लङि अमृष्यत् अमृष्यताम् अमृष्यन् अमृष्यः अमृष्यतम् अमृष्यत अमृष्यम् अमृष्याव अमृष्याम। आत्मनेपदे अमृष्यता अमृष्येताम् अमृष्यन्त अमृष्यथाः अमृष्येताम् अमृष्यध्वम् अमृष्ये अमृष्यावहि अमृष्यामहि। विधिलिङि मृष्येत् मृष्येतां मृष्येयुः मृष्येः मृष्येतं मृष्येत मृष्येयं मृष्येव मृष्येम। आत्मनेपदे मृष्येता मृष्येयातां मृष्येरन् मृष्येथाः मृष्येयाथां मृष्यति मृष्येध्वं मृष्येय मृष्येवहि मृष्येमहि। विधिलिङि मृष्यात् मृष्यास्तां मृष्यासुः मृष्याः मृष्यास्तं मृष्यास्ता मृष्यासं मृष्यास्व मृष्यास्म। आशीर्लिङि मर्षिषीष्ट मर्षिषीयास्तां मर्षिषीरन्। नाम आत्मनेपदे मर्षिषीष्ठाः मर्षिषीयास्थां मर्षिषीध्वं मर्षिषीय मर्षिषीवहि मर्षिषीमहि। लुङि अमर्षीत् अमर्षिष्टाम् अमर्षिषुः अमर्षीः अमर्षिष्टम् अमर्षिष्टा अमर्षिषम् अमर्षिष्व अमर्षिष्म। आत्मनेपदे अमर्षिष्टा अमर्षिषाताम् अमर्षिषत अमर्षिष्ठाः अमर्षिषाताम् अमर्षिध्वम् अमर्षिषि अमर्षिष्वहि अमर्षिष्महि। लृङि परस्मैपदे अमर्षिष्यत् अमर्षिष्येताम् अमर्षिष्यत् अमर्षिष्यताम् अमर्षिष्यन् अमर्षिष्यः अमर्षिष्यत् तम् अमर्षिष्यत अमर्षिष्यम् अमर्षिष्याव अमर्षिष्याम। आत्मनेपदे अमर्षिष्यत अमर्षिष्येताम् अमर्षिष्यन्त अमर्षिष्यथाः अमर्षिष्येथाम् अमर्षिष्यध्वम् अमर्षिष्ये अमर्षिष्यावहि अमर्षिष्यामहि इति इमानि रूपाणि भवन्ति। मृष इति धातोः अग्रे धातुः अस्ति शुचिर। मृषधातोः तु मूले मृष्यति मृष्यते ममर्षं ममृषेति एकमेक द्वयं द्वयं रूपं लटः लिटः च उक्तम्। अग्रे अस्ति शुचिरपूती भावे इति कथयति शुच्यतीति कः विशेषः? पूतिभावे पूतिभावः क्लेदः इति कथयति। क्लेदो नाम तदेव नाम आर्द्रत्वं भवति खलु आर्द्रीभवनं तादृशे अर्थे पूतिभाव इति शब्दस्य शब्दः ग्राह्यः तस्मिंश्च अर्थे अयं धातुः भवति। तत्र मूले किमुक्तं शुचिरपूतिभावे पूतिभावः क्लेदः शुच्यति शुच्यते शुशोच शुशुचे अशुचत् अशोचीत् अशोचिष्ट नाम तदेव इदितो वा इत्यपि स्मर्तव्यम्। व्याख्याता कथयति क्लिन्नः भवति इत्यर्थः। शुच्यति इति मूले क्रियापदमुक्तं खलु कोऽर्थः क्लिन्नः भवति।
अग्रे कथयति अशुचत् इति इरितत्वात् अङ् इति भावः। सम्यक्। विशेषाः सर्वेपि उक्ताः स्मारिताः मूले अपि व्याख्यायामपि। अतः अधुना सर्वाणि रूपाणि वदामः। तत्र लटि शुच्यति शुच्यति शुच्यतः शुच्यन्ति शुच्यसि शुच्यथः शुच्यथा शुच्यामि शुच्यावः शुच्यामः। आत्मनेपदे शुच्यते शुच्येते शुच्यन्ते शुच्यसे शुच्येथे शुच्यध्वे शुच्ये शुच्यावहे शुच्यामहे। परस्मैपदे लिटि शुशोच शुशुचतुः शुशुचुः शुशोचिथ शुशुचुथुः शुशुचा शुशोच शुशुचिव शुशुचिम। आत्मनेपदे शुशुचे शुशुचाते शुशुचिरे शुशुचिषे शुशुचाथे शुशुचिद्धे शुशुचे शुशुचिवहे शुशुचिमहे। लुटि परस्मैपदे शोचिता शोचितारो शोचितारः शोचितासि शोचितास्थः शोचितास्थ शोचितास्मि शोचितास्वः शोचितास्मः। आत्मनेपदे शोचिता शोचितारो शोचितारः शोचितासे शोचितासाथे शोचिताध्वे शोचिताहे शोचितास्वहे शोचितास्महे। लृटि परस्मैपदे शोचिष्यति शोचिष्यतः शोचिष्यन्ति शोचिष्यसि शोचिष्यथः शोचिष्यथ शोचिष्यामि शोचिष्यावः शोचिष्यामः। आत्मनेपदे शोचिष्यते शोचिष्येते शोचिष्यन्ते शोचिष्यसे शोचिष्येथे शोचिष्यध्वे शोचिष्ये शोचिष्यावहे शोचिष्यामहे। लोटि परस्मैपदं शुच्यति शुच्यतात् शुच्यतां शुच्यन्तु शुच्यतात् शुच्यतं शुच्यतं शुच्यता शुच्यानि शुच्याव शुच्याम। आत्मनेपदे शुच्यतां शुच्येतां शुच्यन्तां शुच्यस्व शुच्येतां शुच्यध्वं शुच्यै शुच्यावहै शुच्यामहै। लङि परस्मैपदे अशुच्यत् अशुच्यताम् अशुच्यम् अशुच्यः अशुच्यतम् अशुच्यत अशुच्यम् अशुच्याव अशुच्याम। आत्मनेपदे अशुच्यता अशुच्येताम् अशुच्यन्त अशुच्यथाः अशुच्येताम् अशुच्यध्वम् अशुच्ये अशुच्यावहि अशुच्यामहि। विधिलिङि परस्मैपदे शुच्येत् शुच्येतां शुच्येयुः शुच्येः शुच्येतं शुच्येत शुच्येयं शुच्येव शुच्येम। विधिलिङि शुच्ये नाम आत्मनेपदपक्षे शुच्येता शुच्येत शुच्येयातां शुच्येरन् शुच्येथाः शुच्येयाथां शुच्येध्वं शुच्येय शुच्येवहि शुच्येमहि। आशीर्लिङि परस्मैपदे शुच्यात् शुच्यास्तां शुच्यासुः शुच्याः शुच्यास्तं शुच्यास्त शुच्यासं शुच्यास्व शुच्यास्म। समीचीनम्। ततः आत्मनेपदपक्षे शोचिशीष्ट शोचिषीयास्तां शोचिषीरन् शोचिशीष्ठाः शोचिषीयास्तां शोचिषीध्वं शोचिषीय शोचिषीवहि शोचिषीमहि। लुङि परस्मैपदे तत्र इरितो वा इति स्मर्तव्यम्। अतः द्विविधानि रूपाणि भविष्यन्ति परस्मैपदपक्षे। अङः पक्षे अशुचत् अशुचत् अशुचताम् अशुचन् अशुचः अशुचतम् अशुचत अशुचम् अशुचाव अशुचाम। आत्मनेपदपक्षे अशोचीत अशोचिष्टाम् अशोचिषुः अशोचीः अशोचिष्टम् अशोचिष्ट अशोचिषम् अशोचिष्व अशोचिष्म। आत्मनेपदपक्षे अशोचिष्ट अशोचिषाताम् अशोचिषत अशोचिष्ठाः अशोचिषाथाम् अशोचिध्वम् अचोषिषि अशोचिषि अशोचिष्वहि अशोचिष्महि। लङि परस्मैपदे अशोचिष्यत् अशोचिष्यताम् अशोचिष्यन् अशोचिष्यः अशोचिष्यतम् अशोचिष्यत अशोचिष्यम् अशोचिष्याव अशोचिष्याम। ततः लृङ्लकारे आत्मनेपदे अशोचिष्यत अशोचिष्येताम् अशोचिष्यन्त अशोचिष्यथाः अशोचिष्येताम् अशोचिष्यध्वम् अशोचिष्ये अशोचिष्यावहि अशोचिष्यामहि इति इमानि रूपाणि भवन्ति। णः बन्धने इत्यस्य अग्रधातुः व्याख्याता कथयति णोपदेशोऽयम् अनिट् ननाह नेहतुः भारद्वाजनियमात्थलिवेट् इति मत्वा आह नेहित ननद्ध इति इट्पक्षे थलिजसेटि इति एत्वाभ्यासलोपौ इडभावे तु नहोधः इति हस्य ध इति भावः। एवं खलु।
मूले नह्यति नह्यते ननाह नेहित ननद्ध नेहे नद्धा नत्स्यति अनात्सीत् इत्यादीनि रूपाणि उक्तानि सन्ति विशेषस्मारणपूर्वकम्। अधुना वयं तत्र अस्य धातोः क्रमशः सर्वाणि रूपाणि वदामः। लटि परस्मैपदे नह्यति नह्यतः नह्यन्ति नह्यसि नह्यथः नह्यथ नह्यामि नह्यावः नह्यामः। आत्मनेपदे नह्यते नह्येते नह्यन्ते नह्यसे नह्येथे नह्यध्वे नह्ये नह्यावहे नह्यामहे। अपि च तदेव उभयपदी अयं धातुः भवति। बन्धनार्थे सकर्मकः च अयं धातुः भवति। लिटि परस्मैपदे ननाह नेह तुः नेहुः तदेव एत्वाभ्यासलोपौ स्मर्तव्यौ। अत एकः मध्येनादेशादेर्लिटित्यनेन नेहिथ नेह थुः नेह ननाह ननः अर्थात् अणलुत्तमो वा इति रूपद्वयं नेहिव नेहिम। आत्मनेपदपक्षे अत्र सर्वत्रापि भविष्यति एत्वाभ्यासलोपौ भविष्यतः। नेहे नेहाते नेहिरे नेहिषे नेहाथे नेहिध्वे नेहिषे नेहे नेहिवहे नेहिमहे। परस्मैपदे लोटि नद्धा नद्धारो नद्धारः नद्धासि नद्धास्थः नद्धास्थ नद्धास्मि नद्धास्वः नद्धास्मः। यतोहि अनिट् खलु अयं धातुः अतः। लुटि आत्मनेपदे नद्धा नद्धारो नद्धारः नद्धासे नद्धासाथे नद्धाध्वे नद्धाहे नद्धास्वहे नद्धास्महे। लिटि परस्मैपदे नत्स्यति नत्स्यतः नत्स्यन्ति नत्स्यसि नत्स्यथः नत्स्यथः नत्स्यामि नत्स्यावः नत्स्यामः। आत्मनेपदे नत्स्यते नत्स्येते नत्स्यन्ते नत्स्यसे नत्स्येथे नत्स्यध्वे नत्स्ये नत्स्यावहे नत्स्यामहे। लोटि परस्मैपदे नह्यतु नह्यतात् नह्यतां नह्यन्तु नह्य नह्यतात् नह्यतं नह्यत नह्यानि नह्याव नह्याम। आत्मनेपदे नह्यतां नह्येतां नह्यन्तां नह्यस्व नह्येधां नह्यध्वं नह्यै नह्यावहै नह्यामहै। लटि परस्मैपदे क्षन्तव्य लङि परस्मैपदे अनह्यत् अनह्यताम् अनह्यन् अनह्यः अनह्यतम् अनह्यत अनह्यम् अनह्याव अनह्याम। आत्मनेपदे अनह्यत अनह्येताम् अनह्यन्त अनह्यथाः अनह्येथाम् अनह्यध्वम् अनह्ये अनह्यावहि अनह्यामहि। विधिलिङि परस्मैपदे नह्येत् नह्येतां नह्येयुः नह्येः नह्येतं नह्येत नह्येयं नह्येव नह्येम। सम्यक्। आत्मनेपदे नह्येत नह्येयातां नह्येरन् नह्येथाः नह्येयाथां नह्येध्वं नह्येय नह्येवहि नह्येमहि। परस्मैपदपक्षे नह्यात् नह्यास्तां नह्यासुः नह्याः नह्यास्तं नह्यास्त नह्यासं नह्यास्व नह्यास्म। आत्मनेपदपक्षे नत्सीष्ट नत्सीयास्तां नत्सीरन् नत्सीष्ठाः नत्सीयास्थां नत्सीध्वं नत्सीय नत्सीवहि नत्सीमहि। लुङि परस्मैपदे अनात्सीत् अनात्थाम् अनात्सुः अनात्सीः अनात्थम् अनात्थ अनात्सम् अनात्स्व अनात्स्म। आत्मनेपदे अनद्ध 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 अनत्साताम् अनत्सत अनद्धाः अनत्साताम् अनद्धम् अनत्सि अनत्स्वहि अनत्स्महि। लुङि परस्मैपदे अनत्स्यत् अनत्स्यताम् अनत्स्यन् अनत्स्यः अनत्स्यतम् अनत्स्यत अनत्स्यम् अनत्स्याव अनत्स्याम। आत्मनेपदपक्षे अनत्स्यत अनत्स्येताम् अनत्स्यन्त अनत्स्यथाः अनत्स्येधाम् अनत्स्यध्वम् अनत्स्ये अनत्स्यावहि अनत्स्यामहि इति इमानि रूपाणि भवन्ति अस्य धातोः। अग्रे रञ्ज रागे इत्यस्ति तत्र मूले
ननाः नेहितः नैव रज्यति रज्यते इति रूपद्वयमुक्तमस्ति। व्याख्याता कथयति अनिट् रज्यति इति कथयति अनिदिताम् इति न लोपिति भावः। अनिदितां हरबधायाः इति पठितं खलु पूर्वं। कथयति ररञ्ज ररञ्जितुः ररञ्जित ररङ्थ ररञ्जिव रङ्क्ता इत्यादिना इति इमानि रूपाणि अत्र भवन्ति। सम्यक्। अतः अस्य क्रमशः रूपाणि वदामः। लटि परस्मैपदे रज्यति रज्यतः रज्यन्ति रज्यसि रज्यतः रज्यथ अकर्मकः अयम् एवं खलु। रागार्थे तेन रक्तं रागात् इत्यादिषु भवति खलु। अस्तु रज्यामि रज्यावः रज्यामः आत्मनेपदपक्षे रज्यते रज्येते रज्यन्ते रज्यसे रज्येथे रज्यध्वे रज्ये रज्यावहे रज्यामहे। लिटि परस्मैपदे ररञ्ज ररञ्जतुः ररञ्जुः ररञ्जिथ ररञ्जथुः ररञ्ज ररञ्ज ररञ्जिव ररञ्जिम। आत्मनेपदपक्षे ररञ्जे ररञ्जाते ररञ्जिरे ररञ्जिषे ररञ्जाथे ररञ्जिध्वे ररञ्जे ररञ्जिवहे ररञ्जिमहे। लुटि परस्मैपदे रङ्क्ता रङ्क्तारो रङ्क्तारः रङ्क्तासि रङ्क्तास्थः रङ्क्तास्थः रङ्क्तास्मि रङ्क्तास्वः रङ्क्तास्मः। आत्मनेपदे रङ्क्ता रङ्क्तारो रङ्क्तारः रङ्क्तासे रङ्क्तासाथे रङ्क्ताध्वे रङ्क्ताहे रङ्क्तास्वहे रङ्क्तास्महे। लृटि रङ्क्षति रङ्क्षतः रङ्क्षन्ति रङ्क्षसि रङ्क्षतः रङ्क्षथ रङ्क्ष्यामि रङ्क्ष्यावः रङ्क्ष्यामः। आत्मनेपदपक्षे रङ्क्षते रङ्क्षेते रङ्क्ष्यन्ते रङ्क्षसे रङ्क्षेथे रङ्क्षध्वे रङ्क्षे रङ्क्ष्यावहे रङ्क्ष्यामहे। लोटि परस्मैपदे रज्यतु रज्यतात् रज्यतां रज्यन्तु रज्य रज्यतात् रज्यतं रज्यत रज्यानि रज्याव रज्यामा। तदेव अनिदिताम् इत्यस्य निमित्तेषु सत्सु न लोपः स्मर्तव्यः अवश्यम्। आत्मनेपदे रज्यतां रज्येतां रज्यन्तां रज्यस्व रज्येतां रज्यध्वं रज्यै रज्यावहै रज्यामहि। लङि अरज्यत् अरज्यताम् अरज्यन् अरज्यः अरज्यतम् अरज्यत अरज्यम् अरज्याव अरज्याम इति परस्मैपदे। आत्मनेपदे अरज्यत अरज्येताम् अरज्यन्त अरज्यथाः अरज्येताम् अरज्यध्वम् अरज्ये अरज्यावहि अरज्यामहि। विधिलिङ्गि परस्मैपदे रज्येत् रज्येतां रज्येयुः रज्येः रज्येतं रज्येत रज्येयं रज्येव रज्येम। आत्मनेपदे रज्येत रज्येयातां रज्येरन् रज्येथाः रज्येयाथां रज्येध्वं रज्येय रज्येवहि रज्येमहि। आशीर्लिङ्गि परस्मैपदपक्षे रज्यात् रज्यास्तां रज्यासुः रज्याः रज्यास्तं रज्यास्ता रज्यासं रज्यास्व रज्यास्म। आत्मनेपदपक्षे रङ्क्षीष्ट रङ्क्षीयास्तां रङ्क्षीरन् रङ्क्षीष्ठाः रङ्क्षीयास्थां रङ्क्षीध्वं रङ्क्षीय रङ्क्षीवहि रङ्क्षीमहि। कर्तरि क्षन्तव्यः लुङि परस्मैपदे अरङ्क्त अरङ्क्ता अरङ्क्षाताम् अरङ्क्षत अरङ्क्थाः अरङ्क्षाथाम् अरङ्क्ध्वम् अरङ्क्षि अरङ्क्ष्वहि अरङ्क्ष्महि। लृङि परस्मैपदे अरङ्क्षत् अरङ्क्षताम् अरङ्क्षन् अरङ्क्षः अरङ्क्षतम् अरङ्क्षत् अरङ्क्षत अरङ्क्षम् अरङ्क्षाव अरङ्क्ष्याम। लृङि आत्मनेपदे अरङ्क्षत अरङ्क्षेताम् अरङ्क्षन्त अरङ्क्षथाः अरङ्क्षेथाम् अरङ्क्षध्वम् अरङ्क्षे अरङ्क्ष्यावहि अरङ्क्ष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे धातुः भवति शप आक्रोशे इति। तस्य रूपद्वयं मूल्ये दृश्यते शप्यति शप्यते। अन्यानि रूपाणि वयं वदामः। शप्यति शप्यतः शप्यन्ति शप्यसि शप्यथः शप्यथ शप्यामि शप्यावः शप्यामः। आत्मनेपदे शप्यते शप्येते शप्यन्ते शप्यसे शप्येथे शप्यध्वे शप्ये शप्यावहे शप्यामहे। लिटि परस्मैपदे शशाप शेपतुः शेपुः
शेपिथ थरि च सेटि इति स्मर्तव्यं। शेपिथ शेपथुः शेप शशाप शशपशेपिव शेषि शेपिम। लिटि आत्मनेपदे शेपे शेपाते शेपिरे। मध्यमपुरुषे कथं शेपिषे शेपाथे शेपिध्वे शेपे शेपिवहे शेपिमहे। लुटि शप्ता शप्तारौ शप्तारः शप्तासि शप्तास्थः शप्तास्था शप्तास्मि शप्तास्वः शप्तास्मः। आत्मनेपदपक्षे शप्ता शप्तारौ शप्तारः शप्तासे शप्तासाथे शप्ताध्वे शप्ताहे शप्तास्वहे शप्तास्महे। लृटि परस्मैपदे शप्स्यति शप्स्यतः शप्स्यन्ति शप्स्यसि शप्स्यथः शप्स्यथः शप्स्यामि शप्स्यावः शप्स्यामः। आत्मनेपदपक्षे शप्स्यते शप्स्येते शप्स्यन्ते शप्स्यसे शप्स्येथे शप्स्यध्वे शप्स्ये शप्स्यावहे शप्स्यामहे। लोटि परस्मैपदे शप्यतु शप्यतात् शप्यतां शप्यन्तु शप्य शप्यतात् शप्यतं शप्यत शप्यानि शप्यावः शप्याव शप्यामः। आत्मनेपदपक्षे शप्यतां शप्येतां शप्यन्तां शप्यस्व शप्येतां शप्यध्वं शप्यै शप्यावहै शप्यामहै। कर्तरि परस्मैपदे लङि परस्मैपदे अशप्यत् अशप्यताम् अशप्यन् अशप्यः अशप्यतम् अशप्यत अशप्यम् अशप्याव अशप्याम। आत्मनेपदपक्षे अशप्यत अशप्येताम् अशप्यन्त अशप्यथाः अशप्येताम् अशप्यध्वम् अशप्ये अशप्यावहि अशप्यामहि। विधिनि शप्येत् शप्येत शप्येयातां शप्येरन् शप्ये शप्येथाः शप्येयाथां शप्येध्वं शप्येय शप्येवहि शप्येमहि। आशीलिङ्गि परस्मैपदपक्षे शप्यात् शप्यास्तां शप्यासुः शप्याः शप्यास्तं शप्यास्ता शप्यासं शप्यास्व शप्यास्म। आत्मनेपदे शप्सीष्ट शप्सीयास्तां शप्सीरन् शप्सीष्ठाः शप्सीयास्तां शप्सीध्वं शप्सीय शप्सीवहि शप्सीमहि। लुङि परस्मैपदे अशाप्सीत् अशाप्साताम् अशाप्सुः अशाप्सीः अशाप्तम् अशाप्ता। पुनः वदामि प्रथमपुरुषे अशाप्सीत् अशाप्साताम् अशाप्सुः वदवृजलन्तस्या च इति वृद्धिः इति चिन्तयामि। अशाप्सीः अशाप्सतम् अशाप्तम् अशाप्ता अशाप्सम् अशाप्स्व अशाप्स्म। आत्मनेपदपक्षे अशप्ता अशप्साताम् अशप्सता अशप्थाः अशप्साताम् अशप्ध्वम् अशप्सि अशप्सवहि अशप्समहि। लृङि परस्मैपदे अशप्स्यत् अशप्स्यताम् अशप्स्यन् अशप्स्यः अशप्स्यतम् अशप्स्यत अशप्स्यम् अशप्स्याव अशप्स्याम। लृङि आत्मनेपदे अशप्स्यत अशप्स्येताम् अशप्स्यन्त अशप्स्यथाः अशप्स्येथाम् अशप्स्यध्वम् अशप्स्ये अशप्स्यावहि अशप्स्यामहि इति इमानि रूपाणि भवन्ति। अग्रे उच्यते अथैकादशेति व्याख्यात्र मूले द्रष्टव्यम्। अथैकादशानुदात्तेतः नाम इतः अग्रे एकादशधातवः अस्माभिः अनुदात्तेतः पठनीयाः सन्ति इति। तत्र कथयति लिश अल्पीभावे इत्यन्ताः इत्यर्थः। नाम इत आरभ्य लिश अल्पीभावे एतद्धातुपर्यन्ताः अनुदात्तेतः पठनीयाः वर्तन्ते। अतः विषयः स्पष्टः भवति यत् अनुदात्तं इत आत्मनेपदम् इत्यनेन विधानेन एते सर्वेपि एकादशधातवः आत्मनेपदत्वम् अर्हन्ति आत्मनेपदत्वं प्राप्नुवन्ति इति। समीचीनं भवतु। तत्र
लट् लकारे पद्यते पद्येते पद्यन्ते पद्यसे पद्येथे पद्यध्वे पद्ये पद्यावहे पद्यामहे लिटि शन्न भवति। अतः पेदे पेदाते पेदिरे पेदिषे पेदाथे पेदिध्वे पेदे पेदावहे पेदामहे पेदे पेदिवहे पेदिमहे। व्याख्याता कथयति पदगतौ अनिट् इति। आम्, अस्य लुङि कश्चन विशेषः वक्ष्यते। सम्यक्। आशीर्लिङ्गं यावत् अन्यानि रूपाणि वयं वदामः। अस्तु, लिटि सम्पन्नानि। लुटि पत्ता पत्तारौ पत्तारः अनिट् अस्ति खलु धातुः। पत्तासे पत्तासाथे पत्ताध्वे पत्ताहे पत्तास्वहे पत्तास्महे। एवं खलु सकर्मकः च अयं धातुः भवति आत्मनेपदी। तत्र लृट्लकारे पत्स्यते पत्स्येते पत्स्यन्ते पत्स्यसे पत्स्येथे पत्स्यध्वे पत्स्ये पत्स्यावहे पत्स्यामहे। लोटि पद्यतां पद्येतां पद्यन्तां पद्यस्व पद्येधां पद्यध्वं पद्यै पद्यावहै पद्यामहै। लङि अपद्यत अपद्येताम् अपद्यन्त अपद्यथाः अपद्येथाम् अपद्यध्वम् अपद्ये अपद्यावहि अपद्यामहि। विधिलिङि पद्येत पद्येयातां पद्येरन् पद्येथाः पद्येयाथां पद्येध्वम् पद्येय पद्येवहि पद्येमहि। आशीर्लिङि पत्सीष्ट पत्सीयास्तां पत्सीरन् पत्सीष्ठाः पत्सीयास्थां पत्सीध्वम् पत्सीय पत्सीवहि पत्सीमहि। लुङि अपादि इत्यादीनि रूपाणि साधनीयानि सन्ति। तदर्थमग्रे कश्चन विशेषः उच्यते। व्याख्याता कथयति चिण्ते पदः इत्येव च सूत्रं मूले अपि तत्र आरब्धं वर्तते। सम्यक्। चिण् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। ते इति सप्तमी विभक्तेः एकवचनान्तं भवति। पदः इति पञ्चम्यन्तं पद् इति एतस्य पञ्चमी विभक्तेः एकवचनान्तं भवति। समीचीनं। तत्र कथयति पदश्च्लेरिति नाम सूत्रार्थं यदि पश्यामः, पदः च्लेः नाम पद इत्येतस्मात् विहितः यः च्लिः च्लेः चिण् स्यात् त शब्दे परे। च्लि इत्यस्य स्थाने चिण् इति भवति। त इति यदा शब्दः परतः भवति तदा कुतः एतावान् अर्थः लब्धः इति चेत् तत्र कथयति पदश्च्लेरिति च्ले सिच् इत्यतः च्लेः इत्यनुवर्तते इति भावः। सम्यक्। तस्य अनुवृत्तिः लब्धः चेत् सूत्रार्थः अपि तत्र सरलतया निर्मितः भवति। कथयति आत्मनेपदप्रथमैकवचने इत्यर्थः। ते इत्यनेन आत्मनेपदे प्रथमाविभक्तेः एकवचनं त इति प्रत्ययः विवक्षितः इति भावः। सम्यक्। कथयति इदञ्च भाष्ये स्पष्टं नाम ते इत्यत्र त इति आत्मनेपद पदसंज्ञकः त इति प्रत्ययः एव ग्राह्यः इति कथमुच्यते चेत् भाष्ये तत्र व्याख्यातत्वात्। सम्यक्। आम्, तर्हि तत्र वस्तुतः रूपं तु साधनीयमस्ति अपादि, परन्तु ऋणत्वविशेषसहितं रूपं मूले कथयन्नस्ति प्रण्यपादि। एवं खलु। तत्र प्रणि इति उपसर्गद्वयपूर्वकात् पदधातोः तप्रत्ययः विकरणप्रत्ययः च्ली च्लेः चिण् चिणः इ अवशिष्यते उपधा वृद्धौ केन अत उपधायाः यतो हि चिणित वर्तते अतः उपधा वृद्धौ अपाद् इ त चिणो लुक् सूत्रं पूर्वं पठितमस्ति। चिणो लुक् इत्यनेन त इत्येतस्य लुक् भवति। तदेव कथयति इति त शब्दस्य लोपः नेरगदनदि इति णत्वमिति भावः।
प्रण्यपादी। उपसर्गरहितस्तु प्रयोगः तत्र अपादि इति तावदेव। सम्यक्। मूले अप्साताम् अप्सता इति रूपद्वयमितोपि उक्तं वर्तते। अतः सर्वाणि रूपाणि वदामः। अपादि अपत्साताम् अपत्सता अपत्थाः अपत्साथाम् अपध्वम् अपत्सि अपत्स्वहि अपत्स्महि। सम्यक्। लृङि अपत्स्यत अपत्स्येताम् अपत्स्यन्त अपत्स्यथाः अपत्स्येथाम् अपत्स्यध्वम् अपत्स्ये अपत्स्यावहि अपत्स्यामहि इति इमानि रूपाणि भवन्ति। सम्यक्। ततः अग्रे धातुः भवति खिददैन्ये इति। दैन्यार्थकः अयं धातुः भवति। खिद्यते, चिखिदे, खेत्ता, अखित्ता इत्यादीनि रूपाणि मूले दृश्यन्ते। सर्वाणि वदामः। खिद्यते, खिद्येते, खिद्यन्ते, खिद्यसे, खिद्येथे, खिद्यत्वे, खिद्ये, खिद्यावहे, खिद्यामहे। लिटि चिखिदे, चिखिदाते, चिखिदिरे, चिखिदिषे, चिखिदाथे, चिखिदित्वे, चिखिदे, चिखिदिवहे, चिखिदिमहे। लुट् खेत्ता, खेत्तारो, खेत्तारः, खेत्तासे, खेत्तासाथे, खेत्ताध्वे, खेत्ताहे, खेत्तास्वहे, खेत्तास्महे। लृटि खेत्स्यते, खेत्स्येते, खेत्स्यन्ते, खेत्स्यसे, खेत्स्येथे, खेत्स्यध्वे, खेत्स्ये, खेत्स्यावहे, खेत्स्यामहे। लोटि खिद्यतां, खिद्येतां, खिद्यन्तां, खिद्यस्व, खिद्येथां, खिद्यध्वं, खिद्यै, खिद्यावहे, खिद्यामहि। लङि अखिद्यत, अखिद्येताम्, अखिद्यन्त, अखिद्यथाः, अखिद्येथाम्, अखिद्यध्वम्, अखिद्ये, अखिद्यावहि, अखिद्यामहि। विधिलिङि खिद्येता, खिद्येयातां, खिद्येरन्, खिद्येथाः, खिद्येयाथां, खिद्येध्वं, खिद्येय, खिद्येवहि, खिद्येमहि। आशीर्लिङि खित्सीष्ट, खित्सीयास्तां, खित्सीरन्, खित्सीष्ठाः, खित्सीयास्थां, खित्सीध्वं, खित्सीय, खित्सीवहि, खित्सीमहि। लुङि अखित्ता, अखित्साताम्, अखित्सत, अखित्थाः, अखित्साथाम्, अखिध्वम्, अखित्सि, अखित्स्वहि, अखित्स्महि। लृङि अखेत्स्यत, अखेत्स्येताम्, अखेत्स्यन्त, अखेत्स्यथाः, अखेत्स्येथाम्, अखेत्स्यध्वम्, अखेत्स्ये, अखेत्स्यावहि, अखेत्स्यामहि इति खिद् इति धातोः रूपाणि भवन्ति। विदसत्तायाम् इत्यस्ति अग्रे धातुः। मूले विद्यते, वेत्ता इति रूपद्वयं दत्तमस्ति। व्याख्याता कथयति वेत्तेति, कथयति अनिडयमिति भावः। लिटि क्रादिनियमादिट् एवं बुधधातुरपि अस्तु। अस्य आदौ रूपाणि वदामः। कस्य? विद् इत्येतस्य। विद्यते, विद्येते, विद्यन्ते, विद्यसे, विद्येथे, विद्यध्वे, विद्ये, विद्यावहे, विद्यामहे। सम्यक्। ततः लिट्लकारे विविदे, विविदाते, विविदिरे, विविदिषे, विविदाथे, विविदिध्वे, विविदे, विविदिवहे, विविदिमहे इति इमानि रूपाणि भवन्ति। सम्यक्। ततः अग्रे तत्र लुट्लकारः भवति। वेत्ता, वेत्तारौ, वेत्तारः, वेत्तासे, वेत्तासाथे, वेत्ताध्वे, वेत्ताहे, वेत्तास्वहे, वेत्तास्महे। लृटि तत्र वेत्स्यते, वेत्स्येते, वेत्स्यन्ते, वेत्स्यथे, वेत्स्यध्वे, वेत्स्यध्वे, वेत्स्यसे, वेत्स्येथे, वेत्स्यध्वे, वेत्स्ये, वेत्स्यावहे, वेत्स्यामहे। लोटि
विद्यतां विद्येतां विद्यन्तां विद्यस्व विद्येतां विद्यत्वं विद्यै विद्यावहै विद्यामहै लङि अविद्यता अविद्येताम् अविद्यन्त अविद्यथाः अविद्येताम् अविद्यत्वम् अविद्ये अविद्यावहि अविद्यामहि विधिलिङि विद्येता विद्येयातां विद्येरन् विद्येथाः विद्येयाथां विद्येत्वं विद्येय विद्येवहि विद्येमहि ततः अग्रे आशीर्लिङ्लकारः भवति वित्सीष्ट वित्सीयास्तां वित्सीरन् वित्सीष्ठाः वित्सीयास्तां वित्सीत्वं वित्सीय वित्सीवहि वित्सीमहि लुङि अवित्ता अवित्साताम् अवित्सत अवित्थाः अवित्साथाम् अवित्वम् अवित्सी अवित्स्वहि अवित्स्महि लृङि अवेत्स्यत अवेत्स्येताम् अवेत्स्यन्त अवेत्स्यथाः अवेत्स्येथाम् अवेत्स्यध्वम् अवेत्स्ये अवेत्स्यावहि अवेत्स्यामहि सम्यक् बुध तत्र लटि व्याख्यात्र उक्तम् एवं बुधधातोरपि इति लटि बुध्यते बुध्येते बुध्यन्ते बुध्यसे बुध्येथे बुध्यत्वे बुद्धे बुद्ध्यावहि बुद्ध्यामहे लिटि बुबुधे बुबुधाते बुबुधिरे बुबुधिषे बुबुधाथे बुबुधिध्वे बुबुधे बुबुधिवहे बुबुधिमहे सम्यक् ततश्च लुटः रूपं दत्तमस्ति बोद्धा बोद्धा बोद्धारो बोद्धारः बोद्धासे बोद्धास्थाथे बोद्धात्वे बोद्धाहे बोद्धास्महे बोद्धास्वहे बोद्धास्महे व्याख्याता कथयति तासि झषस्ततोर्धोदः इति धकारस्य धकारः लृटि कथयति भोत्स्यते मूले रूपं दत्तमस्ति खलु भोत्स्यते कथयति आम् एकाचो एकाचः इति भष् नाम एकाचो बशो भष् जषन्तस्य स्थोः इत्यनेन भष्पहावः भवति अतः भोत्स्यते भोत्स्येते भोत्स्यन्ते भोत्स्यसे भोत्स्येथे भोत्स्यध्वे भोत्स्ये भोत्स्यावहे भोत्स्यामहे इति इमानि रूपाणि भवन्ति समीचीनं ततः आम् अग्रे आशीलिङ्गः रूपं मूले प्रदत्तं वर्तते परन्तु ततः पूर्वम् अन्यानि रूपाणि अपि वदामः लोटि तावत् बुध्यतां बुध्येतां बुध्यन्तां बुध्यस्व बुध्येतां बुध्यत्वं बुद्ध्यै बुद्ध्यावहि बुद्ध्यामहि सम्यक् ततः लङि अबुध्यता अबुध्येताम् अबुध्यन्त अबुध्यथाः अबुध्येताम् अबुध्यत्वम् अबुध्ये अबुध्यावहि अबुध्यामहि विधिलिङि बुध्येता बुध्येयातां बुद्धेरन् बुद्धेथाः बुद्धेयाथां बुद्धेत्वं बुद्धेय बुद्धेवहि बुद्धेमहि आशीर्लिङि भुत्सीष्ट इति दत्तम् अस्ति एवं खलु अत्रापि तदेव नाम व्याख्याता कथयति लिङ्सिचौ इति कित्वं लिङ्श्चाव आत्मनेपदे दीपजन् इति चिण्विकल्पं मत्वा अस्तु ततः तु अग्रे लुङि उच्यमानम् अस्ति अपि च भष्पः एकाचो बशो भष्टशन्तस्य इत्यनेन भष्पहावोपि अत्र अवगन्तव्यः आशीर्लिङि अतः भुत्सीष्ट भुत्सीयास्तां भुत्सीरन् भुत्सीष्ठाः भुत्सीयास्तां भुत्सीत्वं भुत्सीय भुत्सीवहि भुत्सीमहि लिटि रूपद्वयम् अबोधि अबुद्ध इति कथयति तत्र व्याख्याता कथयति दीपजनबुधपूरिता बुध दीपजनबुध इति अस्ति पश्यन्तु सूत्रे इति चिणविकल्पं मत्वा आह अबोधि अबुद्ध इति सम्यक् अतः अबोधि अबुद्ध अभुत्साताम् अभुत्सत अबुद्धाः अभुत्साथाम् अबुध्वम् अभुध्वम् अभुत्सि अभुत्स्वहि अभुत्स्महि ततः लृटि लृङि अभोत्स्यत अभोत्स्येताम् अभोत्स्यन्त अभोत्स्यथाः अभोत्स्येताम् अभोत्स्यध्वम् अभोत्स्ये अभोत्स्यावहि अभोत्स्यामहि समीचीनम् इति इमानि रूपाणि बुध एवं बुध अवगमने इति धातोः भवन्ति सम्यक् इदानीम् अग्रिमं धातुम् अग्रिमं च विचारं पठामः युधः सम्प्रहारे इति भवति अग्रे धातुः तत्र मूले तावत् युध्यते युयुधे इति रूपद्वयं दत्तं लुटः अपि एकं रूपं दत्तं योद्धा अयुद्धा इति तत्र
लुङः रूपं प्रदत्तं वर्तते। आदौ रूपाणि वदामः, ततः अत्र कश्चन विशेषः अग्रे वक्ष्यते। युध्यते युध्येते युध्यन्ते युध्यसे युध्येते युध्यत्वे युद्धे युध्यावहे युध्यामहे इति लटि। लिटि युयुधे युयुधाते युयुधिरे युयुधिषे युयुधाते युयुधित्वे युयुधे युयुधिवहे युयुधिमहे इति भवन्ति। लुटि योद्धा योद्धारौ योद्धारः योद्धासे योद्धासाथे योद्धाध्वे योद्धाहे योद्धास्वहे योद्धास्महे। लृटि योत्स्यते योत्स्येते योत्स्यन्ते योत्स्यसे योत्स्येते योत्स्यध्वे योत्स्ये योत्स्यावहे योत्स्यामहे। लोटि युध्यतां युध्येतां युध्यन्तां युध्यस्व युध्येतां युध्यध्वं युध्यै युध्यावहै युध्यामहे। लङि अयुध्यता अयुध्येताम् अयुध्यन्ता अयुध्यथाः अयुध्येताम् अयुध्यध्वम् अयुध्ये अयुध्यावहि अयुध्यामहे। विधिलिङि युध्येता युध्येयातां युध्येरन् युध्येथाः युध्येयाथां युध्येध्वं युध्येय युध्येवहि युध्येमहि। आशीर्लिङि युत्सीष्ट युत्सीयास्तां युत्सीरन् युत्सीष्ठाः युत्सीयास्तां युत्सीध्वं युत्सीय युत्सीवहि युत्सीमहि। लुङि अयुद्ध अयुत्साताम् अयुत्सता अयुद्धाः अयुत्साताम् अयुध्वम् अयुत्सि अयुत्स्वहि अयुत्स्महि। लृङ्लकारे अयोत्स्यत अयोत्स्येताम् अयोत्स्यन्त अयोत्स्यथाः अयोत्स्येताम् अयोत्स्यध्वम् अयोत्स्ये अयोत्स्यावहि अयोत्स्यामहि इति इमानि रूपाणि भवन्ति। तत्र उच्यते मूले व्याख्याता इङ्गितं करोति कथं युध्यति इति। मूले कथं युध्यति इति कुतः प्रश्नः कथयति आत्मनेपदित्वात् इति भावः। नाम आत्मनेपदितः खलु आत्मनेपदिनः खलु अस्माभिः पठ्यमानः वर्तन्ते। कथयति समाधत्ते युधम् इच्छति इति क्यच्। युधम् इच्छति इत्येतस्मिन् अर्थे क्यच् भवति। कथयति युधधातोः भाव क्विबन्तः कः युध् इति शब्दः, तस्य द्वितीया विभक्तेः एकवचने युधम् इति भवति। तर्हि युध् एतस्मात् क्यच् भवति। कथयति युधम् इच्छति इत्यर्थे सुपात्मनः क्यचिति क्यजन्तात् परस्मैपदमित्यर्थः। युध्य इति सनादिः धातुः सिद्धः भवति। एवं खलु भाव क्विप् प्रत्ययश्च अग्रे पठिष्यते। अतः युध्य इति सिद्धः भवति, ततः परस्मैपदे सति युध्यति इति रूपं सिद्धं भवति। सम्यक्। कथयति अनुदात्तेत्वप्रयुक्तम् आत्मनेपदमनित्यम् इति समाधानं त्वनुचितं तस्य भाष्यादृष्टत्वेन अप्रामाणिकत्वात्। मूले उक्तं खलु अनुदात्तेत्वलक्षणम् आत्मनेपदम् अनित्यम् इति वा इति परिभाषा पूर्वं पठिता अस्ति खलु। इति वा अत्र भवितुम् अर्हति इति, परन्तु व्याख्याता तत्र खण्डयति। कथयति अनुदात्तेत्तत्प्रयुक्तम् आत्मनेपदम् अनित्यम् इति समाधानं तु अनुचितं, नाम तद् न उचितं। कुतः भाष्ये तन्न दृष्टम्, अतः अप्रामाण्यमेव तस्य। कथयति अतएव व्यत्ययो बहुलम् इति सूत्रभाष्ये प्रतीपमन्य ऊर्मिर्युध्यति इत्यत्र व्यत्ययेन परस्मैपदमित्येव समाहितम्। शेखरादयः उद्ग्रन्थाः अपि अत्र विचारे द्रष्टव्याः। अनुसन्धानात्मकः विषयः भवति, परन्तु भाष्यप्रामाण्यं यदि अस्ति तर्हि तु नूनमेव अनुदात्तेत्वलक्षणम् आत्मनेपदमनित्यमिति किमर्थमाश्रयणीयम् इति तु सत्यमेव। सम्यक् भवतु इति कश्चन अत्र रुचिकरः विशेषः दृष्टः। अग्रे गच्छामः। अनोरुधकाम इति व्याख्याता कथयति। मूले अस्ति खलु अनोरुधकामे। कथयति व्याख्याता अनु इत्युपसर्गात् परः रुधधातुः कामे वर्तते, नाम कामार्थे वर्तते इति भावः। सम्यक्। अनुरुध्यते इति एकं रूपं दत्तमस्ति, अन्यानि रूपाणि वयं वदामः।
अनुरुध्यते अनुरुध्येते अनुरुध्यन्ते अनुरुध्यसे अनुरुध्येथे अनुरुध्यध्वे अनुरुध्ये अनुरुध्यावहे अनुरुध्यामहे। सम्यक् सम्यक्। लिटि तत्र लिट् लकारे प्रकृते रुरुधे एवं स्यात् खलु, यतो हि आत्मनेपदत्वमस्ति। अनु इति योजनीयः, अतः अनुरुरुधे अनुरुरुधाते अनुरुरुधिरे, अनुरुरुधिषे अनुरुरुधाथे अनुरुरुधिध्वे अनुरुरुधे अनुरुरुधिवहे अनुरुरुधिमहे। सम्यक्। लुटि तत्र अनुरोधा अनुरोद्धारौ अनुरोद्धारः अनुरोद्धासे अनुरोद्धासाथे अनुरोद्धाध्वे अनुरोद्धाहे अनुरोद्धास्वहे अनुरोद्धास्महे। लृटि अनुरोत्स्यते अनुरोत्स्येते अनुरोत्स्यन्ते अनुरोत्स्यसे अनुरोत्स्येथे अनुरोत्स्यध्वे अनुरोत्स्ये अनुरोत्स्यावहे अनुरोत्स्यामहे। लोटि अनुरुध्यताम् अनुरुध्येताम् अनुरुध्यन्ताम् अनुरुध्यस्व अनुरुध्येथाम् अनुरुध्यध्वम् अनुरुध्यै अनुरुध्यावहै अनुरुध्यामहै। लङि आडागमः भविष्यति, तच्च उपसर्गात् परतः एव भविष्यति। अतः तत्र नाम वस्तुतः अरुध्यत इति भवेत् खलु, अतः अन्वरुध्यत इति भविष्यति। सम्यक् इति अत्र अवधानं कर्तव्यम्। अन्वरुध्यत अन्वरुध्येताम् अन्वरुध्यन्त अन्वरुध्यथाः अन्वरुध्येथाम् अन्वरुध्यध्वम् अन्वरुध्ये अन्वरुध्यावहि अन्वरुध्यामहि। सम्यक्। ततः विधिलिङि अपि च अडागमविषये सर्वत्र अग्रे तथैव स्मर्तव्यं। तत्र उपसर्गात् परतः धातोः च पूर्वमेव अड् विधेयः। अस्तु। ततश्च विधिलिङ्लकारे अनुरुध्येत अनुरुध्येताम् अनुरुध्येत अनुरुध्येयाताम् अनुरुध्येरन् अनुरुध्येथाः अनुरुध्येयाथाम् अनुरुध्येध्वम् अनुरुध्येय अनुरुध्येवहि अनुरुध्येमहि। सम्यक्। आशीलिङि तत्र रुत्सीष्ट इति भवेत् खलु। अनुरुत्सीष्ट अनुरुत्सीयास्ताम् अनुरुत्सीरन् अनुरुत्सीष्ठाः अनुरुत्सीयास्थाम् अनुरुत्सीध्वम् अनुरुत्सीय अनुरुत्सीवहि अनुरुत्सीमहि। लुङि अन्वरुद्ध अन्वरुत्साताम् अन्वरुत्सत अन्वरुद्धाः अन्वरुत्साताम् अन्वरुध्वम् अन्वरुत्सि अन्वरुत्स्वहि अन्वरुत्स्महि। अपि च लृङ्लकारे लुङि उक्तानि लृङ्लकारे अन्वरोत्स्यत अन्वरोत्स्येताम् अन्वरोत्स्यन्त अन्वरोत्स्यथाः एवम् अन्वरोत्स्येथाम् अन्वरोत्स्यध्वम् अन्वरोत्स्ये अन्वरोत्स्यावहि अन्वरोत्स्यामहि। परन्तु प्रकृते गुणः न भवेत् खलु। अन्वरुत्स्यत इत्येव। अन्वरुत्स्यत अन्वरुत्स्येताम् अन्वरुत्स्यन्त अन्वरुत्स्यथाः अन्वरुत्स्येथाम् अन्वरुत्स्यध्वम् अन्वरुत्स्ये अन्वरुत्स्यावहि अन्वरुत्स्यामहि इति इमानि रूपाणि। सम्यक्। अस्तु। अग्रे धातुः वर्तते अण इति। व्याख्याता कथयति। व्याख्याता किमपि न, सः तु युजधातुं प्रति गतवान्। मूलं पश्यामश्चेत् अणप्राणने इत्यस्ति धातुः। अण्यते आणे अणिता। कथयति मन इति दन्त्यान्तोऽयम् इत्येके। नकारान्ततया अपि केचन पठन्ति, परन्तु अणकारान्ततया अयं धातुः वर्तते। अन्येषां मते केषाञ्चन नकारान्तोऽपि अस्ति इत्युक्तं तावदेव। अस्तु। तर्हि लटि कथं रूपाणि? अण्यते अण्येते अण्यन्ते अण्यसे अण्येथे अण्यध्वे अण्ये अण्यावहे अण्यामहे। लिटि आणे आणाते आणिरे आणिषे आणाथे आणिध्वे आणे आणिवहे आणिमहे। लुटि अणिता अणितारो अणितारः अणितासे अणितासाथे अणिताध्वे
अणिताहे अणितास्वहे अणितास्महे लृटि अणिष्यते अणिष्येते अणिष्यन्ते अणिष्यसे अणिष्येथे अणिष्यध्वे अणिष्ये अणिष्यावहे अणिष्यामहे लोटि अन्यताम् अन्येताम् अन्यन्ताम् अन्यस्व अन्येथाम् अन्यध्वम् अन्यै अन्यावहि अन्यामहै लङि आण्यत आण्येताम् आण्यन्त आण्यथाः आण्येथाम् आण्यध्वम् आण्ये आण्यावहि आण्यामहि विधिलिङि अन्येत अन्येयाताम् अन्येरन् अन्येथाः अन्येयाथाम् अन्येध्वम् अन्येय अन्येवहि अन्येमहि आशिलिङि अणिशिष्ट अणिशीयास्ताम् अणिशीरन् अणिशिष्टाः अणिशीयास्थाम् अणिशीध्वम् अणिशीय अणिशीवहि अणिशीमहि लुङि आणिष्ट आणिषाताम् आणिषत आणिष्ठाः आणिषाथाम् आणिध्वम् आणिषि आणिष्वहि आणिष्महि लृङि आणिष्यत आणिष्येताम् आणिष्यन्त आणिष्यथाः आणिष्येथाम् आणिष्यध्वम् आणिष्ये आणिष्यावहे आणिष्यावहि आणिष्यामहि मतान्तरे अन्यते अन्येते अन्यन्ते अन्यसे अन्येथे अन्यध्वे अन्ये अन्यावहे अन्यामहे लिटि आने आनाते आनिरे आनिषे आनाथे आनिध्वे आने आनिवहे आनिमहे लुटि अनिता अनितारौ अनितारः अनितासे अनितासाथे अनिताध्वे अनिताहे अनितास्वहे अनितास्महे लुटि अनिष्यते अनिष्येते अनिष्यन्ते अनिष्यसे अनिष्येथे अनिष्यध्वे अनिष्ये अनिष्यावहे अनिष्यामहे लोटि अन्यताम् अन्येताम् अन्यन्ताम् अन्यस्व अन्येथाम् अन्यध्वम् अन्यै अन्यावहै अन्यामहै लङि आन्यत आन्येताम् आन्यन्त आन्यथाः आन्येथाम् आन्यध्वम् आन्ये आन्यावहि आन्यामहि विधिलिङि अन्येत अन्येयाताम् अन्येरन् अन्येथाः अन्येयाथाम् अन्येध्वम् अन्येय अन्येवहि अन्येमहि आशीर्लिङि अनिशीष्ट अनिशीयास्ताम् अनिशीरन् अनिशीष्ठाः अनिशीयास्थाम् अनिशीध्वम् अनिशीय अनिशीवहि अनिशीमहि लुङि आनिष्ट आनिषाताम् आनिषत आनिष्ठाः आनिषाथाम् आनिष्ठुम् आनिषि आनिष्वहि आनिष्महि लृङि आनिष्यत आनिष्येताम् आनिष्यन्त आनिष्यथाः आनिष्येथाम् आनिष्यध्वम् आनिष्ये आनिष्यावहे आनिष्यावहि आनिष्यामहि इति इमानि रूपाणि भवन्ति। प्रसिद्धः व्यावहारिकः धातुः अग्रिमः अस्ति असकृतस्माभिः प्रयुज्यते सः अयं भवति मन इति। मनज्ञाने मन्यते मेने मन्ता इति रूपत्रयं प्रदत्तं। रूपाणि वदामः। मन्यते मन्येते मन्यन्ते मन्यसे मन्येथे मन्यध्वे मन्ये मन्यावहे मन्यामहे सकर्मकः अनिट् च लिटि एत्वाभ्यासलोपौ समर्थव्यौ नाम अत एकहलमध्यनादेशादेर्लिटि इति अपि च थलि च सेटि इति मेने मेनाते मेनिरे मेनिषे मेनाथे मेनिध्वे मेने मेनिवहे मेनिमहे लुटि मन्ता मन्दारौ मन्तारः मन्तासे मन्तासाथे मन्ताध्वे मन्ताहे मन्तास्वहे मन्तास्महे लृटि मंस्यते मंस्येते मंस्यन्ते मंस्यसे मंस्येथे मंस्यध्वे मंस्ये मंस्यावहे मंस्यामहे लोटि मन्यतां मन्येतां मन्यन्तां मन्यस्व मन्येथां मन्यध्वं मन्यै मन्यावहै मन्यामहै लङि अमन्यत अमन्येताम् अमन्यन्त अमन्यथाः अमन्येथाम् अमन्यध्वम् अमन्ये अमन्यावहि अमन्यामहि विधिलिङि मन्येत मन्येयातां मन्येरन् मन्येथाः मन्येयाथां मन्येध्वम् मन्येय मन्येवहि मन्येमहि आशीर्लिङि मंसीष्ट मंसीयास्तां मंसीरन् मंसीष्ठाः मंसीयास्थां मंसीध्वम् मंसीय मंसीवहि मंसीमहि लुङि अमंस्त अमंस्त अमंसाताम् अमंसत अमंस्थाः अमंसाथाम् अमन्ध्वम् अमंसि अमंस्वहि अमंस्महि लृङि अमंस्यत अमंस्येताम् अमंस्यन्त अमंस्यथाः अमंस्येथाम् अमंस्यध्वम् अमंस्ये अमंस्यावहि अमंस्यामहि इति इमानि मन ज्ञाने इति धातोः रूपाणि भवन्ति।
युज इति धातोः आरभ्य अन्यानि रूपाणि वयम् अग्रिमे पाठे पठिष्यामः, अन्यान् धातूंश्च अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहर्दिवं तोष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्या पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च दिवादिप्रकरणस्यास्य अस्माकं क्रमे एषः पञ्चमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवतु।